नमस्ते संभाषणकृतं वार्तावाहिनी संस्कृत कार्यक्रमाय शुभस्वागतम् मित्राणि संभाषणकृतं वार्तावाहिनी नित्यं निरन्तरं सातत्यं च संस्कृत संभाषणस्य विकासाय प्रचाराय प्रसाराय च कटिबद्धा अस्ति इति भवन्तः सर्वेपि जानन्ति एव। वयं प्रतिदिनम् एकं सुभाषितं पठित्वा तस्य प्रतिपदार्थम् एवं च विवरणं संस्कृतेन हिंदी भाषया आंग्ल भाषया च जानन्तः स्मः। अद्य वयं पुनरेकवारम् एकं सुभाषितं संस्कृतेन हिंदी भाषया आंग्ल भाषया च ज्ञातुं प्रयत्नं कुर्यामः। अत्र सुभाषितश्लोकः वर्तते। एतं श्लोकं पठित्वा अहं श्रावयामि। सावधानचित्तेन श्लोकं वयं शृणुमः, पश्यामः, वदामः एवं च लिखामः। मस्तिष्के सर्वदा वयं संस्थापयामः, निक्षिपामः। श्लोकमहं पठामि। एकाग्रचित्तेन सावधानचित्तेन च श्लोकं वयं श्रोतुं प्रयत्नं कुर्मः। शैले शैले न माणिक्यं, शैले शैले न माणिक्यं, मौक्तिकं न गजे गजे, मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र, साधवो न हि सर्वत्र, चन्दनं न वने वने, चन्दनं न वने वने। मित्राणि, श्लोकस्य पठनसमनन्तरमेव श्लोकस्य भावं वयम् इदमित्थतया अवगन्तुं शक्नुयामः। यदि लेशमात्रेण सम्भाषणज्ञानम् अस्ति चेत् पर्याप्तं, विभक्तिज्ञानम् अस्ति चेत् पर्याप्तं। विभक्तिज्ञानं यदि भवति तर्हि संस्कृतभाषा श्लोकान् सर्वान् अपि विना अनुवादेन एव अवगन्तुं वयं समर्थाः भवामः, अवगन्तुं वयं शक्नुमः। इदानीम् अहम् एतस्य श्लोकस्य अर्थं वक्तुं प्रयत्नं करोमि। अत्र किमस्ति? शैले शैले न माणिक्यं, शैले शैले न माणिक्यम् इत्युक्ते प्रत्येकस्मिन् पर्वते माणिक्यानि न भवन्ति। मौक्तिकं न गजे गजे, गजानाम् उपरि अपि प्रत्येकस्य गजस्य उपरि सर्वेषां गजानाम् उपरि तत्र तावत् मौक्तिकानि न भवन्ति। सर्वेषां पर्वतानाम् उपरि माणिक्यानि न भवन्ति। एवमेव सर्वेषां गजानाम् उपरि अपि मौक्तिकानि न भवन्ति। एवमेव साधवो न हि सर्वत्र, सर्वत्र इत्युक्ते सर्वेषु अपि स्थलेषु साधवः सज्जनाः न भवन्ति। चन्दनं न वने वने, सर्वेषु अपि अरण्येषु तत्र तावत् चन्दनानि न भवन्ति, चन्दनवृक्षाः न भवन्ति, चन्दनानि न भवन्ति इति श्लोकस्य अर्थः वर्तते। इदानीम् एतस्य श्लोकस्य अर्थमहं प्रतिपदार्थम् अहम् आङ्ग्लभाषया पठामि। वयं सावधानचित्तेन शृण्मः। किं वदति अत्र? शैले शैले एव्री मौण्टेन् नाट् माणिक्यं प्रेशियस् जेम्, मौक्तिकं पर्ल्स्, मौक्तिकम् इत्युक्ते पर्ल्स्, नाट् गजे गजे एलिफेण्ट्स्, साधवः वर्चुयस् पीपुल्, साधवः वर्चुयस् पीपुल्, न हि नाट् एक्सिस्ट् सर्वत्र एव्रिवेर्, चन्दनं साण्डल्वुड् नाट् वने वने एव्री फारेस्ट्। इदानीम् एतस्य भावं वयं संस्कृतेन शृण्मः। माणिक्यं सर्वत्र सर्वपर्वतेषु न लभते, माणिक्यं सर्वपर्वतेषु न लभते, सर्वगजानां मस्तके मौक्तिकं न भवति, सर्ववनेषु चन्दनं न भवति, एवं सज्जनाः अपि सर्वत्र न भवन्ति इति अस्य श्लोकस्य संस्कृतार्थः वर्तते, संस्कृतार्थः अस्ति। इदानीं हिंदी भाषया एतस्य श्लोकस्य भावं ज्ञातुं वयं प्रयतामहे, प्रयत्नं कुर्यामः। किमस्ति हिंदी भाषायाम् अस्य भावः इत्युक्ते माणिक्य किसी विशेष पर्वत में ही होता है, माणिक्य किसी विशेष पर्वत में ही होता है। कुछ लक्षण युक्त हाथियों के मस्तक में ही मोती दिखाई देते हैं। एवमेव चंदन सभी जंगलों में नहीं होते, वैसे ही सज्जन भी हर कहीं दिखाई नहीं देते। उत्तम वस्तुएं अपूर्व और दुर्लभ होती हैं, इसलिए सज्जनों से मिलने का अवसर प्राप्त होता है। तो उस संसर्ग को बनाए
रखना चाहिए। अत्र किम वदति हिंदी भाषायां, इसलिए सज्जनों में मिलने का अवसर प्राप्त होता है तो उस संसर्ग को बनाए रखना चाहिए। तात्पर्य है कि सज्जन संसर्ग माणिक्य मोती तथा चंदन की तरह अमूल्य और अपूर्व है। इदानीम् एतस्य भावं वयं हिंदी भाषया आङ्ग्लभाषया च, हिंदी भाषया ज्ञातवन्तः खलु, इदानीम् आङ्ग्लभाषया ज्ञातुं प्रयत्नं कुर्याम। किमस्ति आङ्ग्लभाषायां? precious gems cannot be seen in every mountain. Precious gems cannot be seen in every mountain. एवमेव sandalwood cannot be found in every forest. Only rare tuskers will have mauktika on their head. Good and noble people are a rarity. Virtuous things are seldom found in society. When you get to meet a righteous person, make sure that you maintain their company. Like gems and sandalwood, it's rare and precious. एतादृशरूपेण इदानीम् एतस्य भावं तेलुगुभाषयापि ज्ञातुं प्रयत्नं कुर्याम। अत्र किं भवति, ఇక్కడ ఏమని చెప్తున్నాడు అంటే శైలే శైలే నా మాణిక్యం, మాణిక్యాలు అన్ని పర్వతాల పైన ఉండవు. అదేవిధంగా గజే గజే ప్రతి ఏనుగు పైన మౌక్తిక ముత్యాలు ఉండవు. సాధవః నహి సర్వత్ర, సాధువులు అంటే మంచివారు సర్వత్ర నభవంతి, అంతటా ఉండరు. చందనం నవనని, ప్రతి వనంలో కూడా చందన వృక్షాలు ఉండవు, చందనం ఉండదు అని ఈ విధంగా అత్ర किं वदामः श्लोकं सः कविः उक्तवान् आसीत्. अत्र तात्पर्यं किमित्युक्ते वयम् उत्तमान् जनान् ग्रहीतुम् उत्तमैः जनैः सह अस्माकं जीवनं च यापयितुं प्रयत्नं कुर्याम. मित्राणि चक्षुषा मनसा वाचा कर्मणा च चतुर्विधं प्रसादयति लोकं यस्तं लोको अनुप्रसीदति. वयं चक्षुषा मनसा वाचा एवमेव कर्मणा अस्माकं प्रवर्तनेन यदि जना लोकं वयं सन्तोषयामः, सः लोकः अपि अस्मान् सन्तोषयति. अतः वयं सर्वदा अपि सज्जनसाङ्गत्यं कर्तुं प्रयत्नं कुर्मः. अस्माकं लोके, अस्माकं गृहे, अस्माकं गृहं परितः समाजं परितः कलाशालां परितः एवं सर्वत्रापि यत्र यत्र सज्जनाः भवन्ति तैः सह वयं साङ्गत्यं कुर्मः. तैः सह सर्वदा अटनं भ्रमणं लेखनं सर्वविध किं कार्यक्रमान् कर्तुं वयं प्रयत्नं कुर्मः. सज्जनसाङ्गत्यमेव तत्र मुक्तिदायकं मोक्षदायकं भवति इति अत्र किं वदामः, अस्य श्लोकस्य तात्पर्यमस्ति. पूर्वैकवारम् अहं श्लोकं पठित्वा अत्र समापयामि. श्लोकं वयम् एकाग्रचित्तेन श्रोतुं प्रयत्नं कुर्मः. शैले शैले न माणिक्यं, शैले शैले न माणिक्यं, गौमौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने. मित्राणि अक्षराणि षड्विधानि भवन्ति. अल्प किं वदामः, तत्र ह्रस्वाक्षराणि दीर्घाक्षराणि अ आ, एवमेव अल्पप्राणाक्षराणि महाप्राणाक्षराणि इत्युक्ते क ख एवं भवति. संयुक्ताक्षराणि रक्त इत्युक्ते ककारः तकारः द्वयमस्ति, रक्त संयुक्ताक्षराणि अनुनासिक अक्षराणि. अतः किं वदामः, ह्रस्वाक्षराणि ह्रस्वरूपेण पठेम उच्चारयामः, दीर्घाक्षराणि दीर्घरूपेण एव उच्चारयामः. अतः भाषायाः उच्चारणमेव तत्र प्राणभूतं भवति. अतः वयं श्लोकपठनसन्दर्भे ह्रस्वाक्षरं ह्रस्वाक्षररूपेण, दीर्घाक्षरं दीर्घाक्षररूपेण, अल्पप्राण अक्षरस्य ध्वनिं किं वदामः अल्पप्राणरूपेण, किं वदामः अल्पप्राण महाप्राणस्य अक्षरध्वनिं महाप्राणरूपेण एव वयम् उच्चारयामः. संयुक्ताक्षरमपि संयुक्ताक्षररूपेण एवमेव अनुनासिकाक्षरम् नासिकाम् उपयुज्य एव वयम् उच्चारयामः. तर्हि अस्माकं सम्पूर्णमपि नखशिखपर्यन्तं तत्र ये स्नायवः भवन्ति, यानि तत्र रक्तकणानि भवन्ति, तानि सर्वाण्यपि रक्तकणानि क्रियाशीलानि भवन्ति. वयं सर्वेपि तत्र संस्कृतभाषा अक्षराणां पदानां वाक्यानां श्लोकानां स्तोत्राणां सूत्राणां मन्त्राणां पठनेन, मन्त्राणां दर्शनेन
మంత్రాणां श्रवणेन మంత్రాणां किं वदामः सम्भाषणेन मुखेन वदनेन सम्भाषणेन किं वदामः एवञ्च लेखनेन स्मरणेन च वयं सर्वेपि धर्मकामिनः अर्थकामिनः मोक्षकामिनः सुकामकामिनः च भवेम। अतः वयं धर्मार्थकाम मोक्ष जनाः भवेम इत्युक्ते एतादृशान् श्लोकान् वारं वारं शृणुमः, वारं वारं वदामः, वारं वारं पठामः, वारं वारं लिखामः, वारं वारं स्मरामः, स्मारयामः च इत्युक्त्वा पुनरेकवारम् अहं श्लोकं पठित्वा समापयामि। शैले शैले नवानिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने इति उक्त्वा अत्र अहं मानितः विरामं स्वीकरोमि। मित्राणि, संस्कृतश्लोकान् वयं यदि कण्ठस्थं कुर्मः तर्हि निश्चयेन अस्माकं बुद्धिगतरोगाः, हृदयगतरोगाः एवं शरीरगतरोगाः सर्वेपि किं भञ्जिताः, निर्मूलिताः, खण्डिताः, अदृश्यं गताः च भवन्ति। श्लोकेषु तादृशं विज्ञानमस्ति, आरोग्यमस्ति। अतः श्लोकान् वयं सर्वदापि कण्ठस्थं कृत्वा वारं वारम् उच्चैः वयं पठामः, पाठयामः च इत्युक्त्वा अहं वाणीतः विरामं स्वीकरोमि। धन्यवादः। नमस्ते। जय श्रीराम।